ज्योतिर्मजं शाश्वतं स्थानं प्राप्य विराजते विनमतां पश्यन् विष्णुवेदमुल्लसतियो विश्वस्य पारे परः तस्मै श्रीरमणाय लोकगुरवे शोकस्य हन्त्रे नमः। हृदयकुहरमध्ये केवलं ब्रह्ममात्रम् अहमहमिति साक्षात् आत्मरूपेण भाति। हृदि विषमनसा स्वं चिन्वता मज्जता वा पवनचलनरोधात् आत्मनिष्ठो भवत्वम्। अङ्कोलं निजबीजसन्ततिः अयस्कान्तोपलं शूचिका साध्वीनैदूह्यम् लताक्षितिरहं सिन्धुसरिद्वल्लभम्। प्राप्नोतीह यथा तथा पशुपतेः पादारविन्दद्वयम्। चेतो वृत्तिरुपेत्यतिष्ठति सदा सा भक्तिरित्युच्यते। भक्तिर्महेशपदपुष्करमावसन्ती कादम्बिनीव कुरुते परितोषवर्षम्। सम्पूरितो भवति यस्य मनस्तटाकः तज्जन्मसस्यमखिलं सफलं च नान्यत्। जननमृतियुतानां सेवया देवतानां न भवति सुखलेशः संशयो नास्ति तत्र। अजनिममृतरूपं साम्बमीशं भजन्ते यह्य परमसौख्यं तेहि धन्या लभन्ते। घटो वा मृत्पिण्डोऽप्यणुरपि च धूमोऽग्निरचलः पटो वा तन्तुर्वा परिहरति किं घोरशमनम्। वृथा कण्ठक्षोभं वहसि तरसा तर्कवचसा पदाम्भोजं शम्भोः भज परमसौख्यं व्रजसुधीः। वक्षस्ताडनशङ्कया विचलितो वैवस्वतो निर्जराः कोटीरोज्ज्वलरत्नदीपकलिकानीराजनं कुर्वते। दृष्ट्वा मुक्तिवधूस्तनोतिनिभृताश्लेषं भवानीपते। यच्चेतस्तव पादपद्मभजनं तस्येह किं दुर्लभम्। नरत्वं देवत्वं नगवनमृगत्वं मशकता पशुत्वं कीटत्वं भवतु विहगत्वादिजननम्। सदा त्वत्पादाब्जस्मरणपरमानन्दलहरी विहारासक्तं चेत् हृदयमिह किं तेन वपुषा। गुहायां गेहे वा बहिरपि वने वाद्रिशिखरे जले वा वह्नौ वा वसतु वसते किं वदफलम्। सदा यस्यैवान्तः करणमपि शम्भो तव पदे स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी। गभीरे कासारे विशति विजने घोरविपिने विशाले शैले च भ्रमति कुसुमार्थं जडमतिः। समर्प्येकं चेतः सरसिजमुमानात भवते सुखेनावस्थातुं जन इह न जानाति किमहो। वटुर्वा गेही वा यतिरपि जटी वा तदितरो नरो वा यः कश्चित् भवतु भव किं तेन भवति। यदीयं हृत्पद्मं यदि भवदधीनं पशुपते तदीयस्त्वं शम्भो भवसि भवभारं च वहसि। आद्या विद्या हृद्गता निर्गतासीत् विद्या हृद्या हृद्गता त्वत्प्रसादात्।
सेवे नित्ये श्रीकरं तत्पदाब्जं भावे मुक्तेर भाजनं राजमूलेः भावे मुक्तेर भाजनं राजमूलेः भावे मुक्तेर भाजनं राजमूलेः कायेन वाचा मनसा इन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं गुरुदेव देव अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष गुरु पुंगवा।